हरि ओम। भवतां सर्वेषामपि अद्यतनकक्षायां स्वागतमस्ति। कथं सन्ति भवन्तः? ध्वनिः गच्छति मम? गणेशवन्दनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अद्य अन्येऽपि न आगतवन्तः? एतावत्पर्यन्तम् अन्ये गतदिवसे जातमासीत् न? स्मरणे अस्ति कस्यापि? हरि ओम्। चलामः वयं। पुत्री जननी जनन्याः पुत्री जनन्याः कृते पुष्पगुच्छं ददाति। पुत्री जनन्याः कृते पुष्पगुच्छं ददाति। भ्राता भगिनी भगिन्याः भ्राता भगिन्याः कृते उपहारं ददाति। तत्र उपहारस्य स्थाने उपायनमपि भवितुं शक्नोति। जननी जनन्याः भगिनी भगन्याः भगन्याः न भगिन्याः भगिनी भगिन्या आं भगिन्याः रोहिणी रोहिण्याः आम् अग्रे सख्याः सख्याः कृते अग्रे प्राच्याः कृते गार्गी गार्ग्याः कृते गार्गी गार्ग्याः कृते आम् पुत्र्याः कृते आम् पुत्री पुत्र्याः कृते गृहिण्याः कृते दामिन्याः कृते शालिन्याः कृते मीनाक्ष्याः कृते माधुर्याः कृते मथुरा कृते स्वामिन्याः कृते स्वामिनी स्वामिन्याः कृते आम् सम्यक् वदतु महोदय। महोदय वदतु भवती। रमा जनन्याः कृते शाटिकां ददाति रमा जनन्याः कृते शाटिकां ददाति सम्यक् जननी जनन्याः अग्रे रमा भगिन्याः कृते आभूषणं ददाति
रमा भगिन्याः कृते आभूषणं ददाति। आम्, सम्यक्। अन्यः वदतु महोदय। रमा रोगिण्याः कृते गुलिकां ददाति। आम्, सम्यक्। अग्रे अन्यः अहं नाम न स्वीकरोमि चेत् भवन्तः न वदिष्यन्ति वा? बहु समस्या अस्ति। रमा सख्या कृते करवस्त्रं ददाति। आम्, रमा सख्याः कृते करवस्त्रं ददाति। अग्रे रमा नलिनी पुस्तकं ददाति। नलिनी नलिन्याः। तर्हि किं भविष्यति? रमा नलिन्याः कृते पुस्तकं ददाति। वदतु महोदय, भवान् वदतु। रमा नलिन्याः कृते पुस्तकं ददाति। अपराजिता महोदय। रमा प्राच्यां कृते पत्रिकां ददाति। सम्यक्। ज्योति जी। ज्योति जी, वदतु वाक्यम्। हम्म? अग्रिमं वदतु। रमा गार्ग्या कृते घटीं ददाति। रमा गार्गी गार्ग्याः। सम्यक्। अग्रे अन्यः कश्चित् वक्तुमिच्छति? ज्ञातवन्तः मन्ये। अम्बा अम्बायाः कृते वदन्तु। भवान् अम्बायाः कृते पानकं दत्तवान्। सम्यक्। अन्यः भवान् अग्रजायाः कृते शाटिकां दत्तवान्। समम्। अन्यः भवान् अनुजायाः कृते चाकलेहं दत्तवान्। अन्यः भवान् लता कृते मधुरं दत्तवान्। लता लतायाः न लता लतायाः कृते। पुनः वदतु भवती। भवान् लता कृते मधुरं दत्तवान्। लतायाः कृते। लता लतायाः। वदतु भवती पुनः। भवान् लतया कृते मधुरं दत्तवान्। लतायाः कृते। लतायाः कृते मधुरं दत्तवान्। सम्यक्। वदतु महोदय। भवान् सख्याः कृते भवान् सख्याः कृते पयोहिमं दत्तवान्। पयोहिमं दत्तवान्। सम्यक्। शिक्षा जी। आं श्रीमान् अहं व्यस्ता अस्मि इदानीं। अस्तु, सर्वज्ञा महोदय। भवान् मालतीयाः कृते तं दत्तवान्। मालती मालत्याः। मालती मालत्याः। भवान् मालत्याः कृते स्यूतं दत्तवान्। मदन महोदय।
मदन महोदय अस्तु अन्नु महोदय भवान् भारतीयां कृते मोदकं दत्तवान्। भारत्याः भारत्याः कृते मोदकं दत्तवान्। कृते मोदकं दत्तवान्। सम्यक्। विजय दुबे जी, विजय दुबे जी। महोदय महोदय मेरी आवाज जा रही है? बिल्कुल जा रही है। भवान् पार्वत्याः रसगोलकं दत्तवान्। सॉरी भवतः ध्वनिः न आगच्छति, मन्ये अन्तर्जालसमस्या स्यात् न। अस्तु, भवान् पार्वत्याः कृते रसगोलकं दत्तवान्। सम्यक्, अग्रे चलामः। दिनचर्या। मम दिनचर्या यथा अहं प्रातः 5:00 ध्यानेन शृण्वन्तु, 5:00 6:00पर्यन्तं योगासनं करोमि। आरम्भं जागरणेन न। अहं 5:00 जागरणं करोमि, 5:00 6:00पर्यन्तं योगासनं करोमि। 6:30 7:00पर्यन्तं स्नानं करोमि। 7:30 8:00पर्यन्तम् अध्ययनं करोमि। 8:30 पूजां करोमि। 9 10पर्यन्तं गृहकार्यं करोमि। 11 पादोन 5पर्यन्तं गच्छामि। 5:15 क्रीडां करोमि। 8:30 अभ्यासं करोमि। 10:08 9 भोजनं करोमि। पादोन 5 निद्रां करोमि। तर्हि वदन्तु, कः कदा किं करोति? न एकमेकं वाक्यं वदन्तु। अहं पञ्चवादनतः षट् वादनपर्यन्तं योगासनं करोमि। अन्यः? सार्धषट्वादनतः सप्तवादनपर्यन्तं स्नानं करोमि। अरे अत्र आवश्यकं नास्ति, यद् लिखितमस्ति तदेव वदन्तु। भवान् कदा किं करोति? 6:30 एव स्नानं करोति? भवतः दिनचर्या का? अत्र तु अहं बोधनार्थम् उक्तवान् आसम्। अत्र भविष्यति वादनं केवलम्। अत्र किन्तु यदि समयः अस्ति तः पर्यन्तं न, मध्ये अस्ति एकमेव अस्ति न। यदि कति वादने जागरति न, कति वादने योगासनं करोति, समयः आरम्भः अथवा निश्चितः अस्ति तथा तत्र, किन्तु समयावधिः अस्ति। अत्र समयावधिः अस्ति 5:00 6:00पर्यन्तम्, अतः तः पर्यन्तम् इति योजनीयमस्ति। किन्तु यदि एवं वदति अहं 5:00 जागरामि न, तर्हि 5:00 जागरणं करोमि, 5:00 6:00पर्यन्तं योगासनं करोमि। तर्हि इस समय से इस समय तक। अधुना ज्ञातवती? गुरुजी, महोदय ध्वनिः न आगच्छति। किम् अन्ये न शृण्वन्ति वा? मम ध्वनिः गच्छति? तर्हि भवत्याः अन्तर्जालसमस्या स्यात् मम ध्वनिः न गच्छति चेत्। अन्ये वदन्तु तावत् वाक्यम्।
अहम् अष्टवादनतः नववादनं महाविद्यालयं गच्छामि। 9वादनपर्यन्तम् 8वादनतः 9वादनपर्यन्तं महाविद्यालयं गच्छामि। शोभनम्। अन्ये अहं सायं हम्म? किं वदन्तु, ध्वनिः न आगच्छति। अहं सार्धनववादनतः अल्पाहारं करोमि। हम्म, सम्यक्। अन्ये अहं सायं 7वादनतः 8वादनं पर्यन्तम् 8वादनपर्यन्तम् तदपि सम्यक्, किन्तु 8वादनपर्यन्तं कक्षां करोमि। हम्म, अस्तु। अन्ये अहम् अहं 12वादनं भोजनं 12वादनं 12वादनतः अहं 12वादनतः सार्धद्वादशवादनं भोजनं करोमि। अस्तु। अन्ये अहं सार्ध 8वादनतया 9वादनपर्यन्तं विद्यालयं गच्छामि। सम्यक्। अन्ये अहं 3वादनतः 3वादनतः न 6वादनपर्यन्तम् 3वादनतः अयं 3वादनतः 6वादनपर्यन्तं शयनं करोमि। अस्तु। अन्ये अहं 10वादनतः 5वादनपर्यन्तं विश्वविद्यालये अध्ययनं करोमि। अन्यः अहं सार्ध 8वादनतः 10वादनपर्यन्तम् अध्ययनं करोमि। तः पर्यन्तं न अत्र अस्ति। अन्ये अभ्यासं तु जातमेव न, कः कदा किं करोति। अग्रे अस्ति जनवरी मासस्य गणेशस्य प्रवासः न। गणेशः जनवरी मासे 10 दिनाङ्कतः 11 दिनाङ्कपर्यन्तं देहलीं गच्छति। 12 दिनाङ्कतः 13 दिनाङ्कपर्यन्तं मथुरां गच्छति। 14 दिनाङ्कतः 16 दिनाङ्कपर्यन्तं भरतपुरं गच्छति। 17 दिनाङ्कतः 18 दिनाङ्कपर्यन्तं आगरानगरं गच्छति। 19 अथवा 19 दिनाङ्कतः 21 दिनाङ्कपर्यन्तं गङ्गापुरं गच्छति। तर्हि वदन्तु एकम् एकं वाक्यम्। अन्येपि अहं फरवरी मासे 25 दिनाङ्कतः 29 दिनाङ्कपर्यन्तं मुम्बईं गच्छामि। सम्यक्। अन्यः अन्येपि वदन्तु। अहं 17 दिनाङ्कतः 19 दिनाङ्कपर्यन्तं पानीपतनगरं गच्छामि। अन्यः
शीघ्रं शीघ्रं वाक्यं वदन्तु चेत् भवद्भ्यः एव अहं भविष्यति। हाँ, दिनाङ्कतः 17 दिनाङ्कपर्यन्तं नागपुरं गच्छामि। सम्यक्। चलन्तु अग्रे चलामः। रुचिः न? तस्य स्वादः कथं भवति न? यथा कारवेल्लस्य स्वादः तिक्तः, आमलकस्य स्वादः कषायः, न? समुद्रजलस्य स्वादः लवणः, जम्बीरस्य स्वादः आम्लः, रसगोलकस्य स्वादः मधुरः। रसगोलकं कीदृशं भवति? मधुरम् अथवा तिक्तम्? मधुरः। मधुर नाम तत्र लिङ्गानुसारं भवति। यदि स्वादः वदामः चेत् मधुरः न, अनन्तरम् अन्यथा स्वादः इति न वदामः। रसगोलकं मधुरं न, जम्बीरम् आम्लं, समुद्रजलं लवणं, मरीचिका कटुः। एवमेव किं कस्य स्वादः किं भवति वदन्तु भवन्तः। कोऽपि किमपि खादति? आमलकं हम्म, स्वाद पपाय स्वादः कस्य स्वादः? आमलकम् आमलकं न, आमलकस्य स्वादः कषायः। आम्, कषायः अस्ति अथवा कषायः भवति। सम्यक्। अपराजिता महोदय? आम्रफलस्य स्वादः मधुरः। आम्। ज्योतिजी? तं भवति। कारवेल्लं तिक्तं भवति। अस्तु, सम्यक्। महोदय सम्यक् अस्ति वा? तिक्तः न, तत्र मरीचिकायाः स्वादः तिक्तः भवति। कारवेल्लस्य कीदृशं भवति? कारवेल्लस्य कटुः भवति, कड़वः। तर्हि कटु करोतु। अस्तु महोदय। कारवेल्लस्य स्वादः कटु। मरीचिकायाः स्वादः तिक्तः भवति। तत्र एवम् अस्ति। सम्यक् वदति। नाम मध्ये अहमपि गतवारमपि दृष्टवान् आसम्। अधुना सम्यक् न? आम्। अग्रे चलामः। अहं गच्छामि, अहं गतवान् अथवा गतवती। तद्दिवसे यत् पठितवन्तः तस्य किञ्चित् पुनः स्मारणम्। अहं गच्छामि, अहं गतवती अहं गतवान्। अस्तु। अहम् आगच्छामि, अहं आगतवती न? अहं पठामि, अहं पठितवती अहं पठितवान्। अहं पठितवान् न, अहं पठितवती। अच्छा, स्त्रीलिंगे पठितवती, पुल्लिंगे पठितवान्। मम अत्र एका अष्टवादनतः इतोपि भविष्यति न कक्षा व्याकरणस्य, तस्मिन्नपि धनमस्ति। अहं खादामि, अहं खादितवती खादितवान् वा खादितवती। पुल्लिंगे खादितवान्, स्त्रीलिंगे खादितवती। अहं पिबामि,
अहं पीतवान् अहं पीतवती अहम हसामि अहं अहं हसितवती पीतवान् अस्तु तर्हि अहं नाम स्वीकरोमि न भवन्तः वदन्तु। तर्हि सीमाजी अहं क्रीडामि। अहं क्रीडितवती विजय दुबे जी अहं क्रीडितवान् अग्रे अग्रे अस्तु तावत् प्रवीण महोदय अहं पीतवान् अहं पश्यामि अहं पश्यामि महोदय अहं पीतवान् दृष्टवती दृष्टवान् पश्यामि दृष्टवान् अपराजिता महोदय अहं दृष्टवान् अपराजिता जी अहं दृष्टवती अग्रे अहं दृष्टवती हाँ सम्यक् अग्रे अग्रिमं वाक्यं वदतु। अहम् उक्तवती अहम् उक्तवती अथवा उदितवती न सर्वज्ञा जी अहं धावितवती ज्योति जी अहं पूजां कृतवती पुनीत जी अहम् उत्थितवान् सीमा महोदय भवती वदतु किं भविष्यति। अहम् उत्थितवती अहम् उत्थितवान् अथवा उत्थितवती। अहम् उपविशामि अमित जी अहम् उपविष्टवान् अथवा अहम् उपविष्टवती आम् सम्यक् उत्तमम्। पश्यन्तु सर्वेपि ये न दृष्टवन्तः ते स्क्रीन्शाट् स्वीकुर्वन्तु कुत्रचित् समस्या अस्ति चेत् अथवा भवन्तः यूट्यूब् मध्ये द्रष्टुं शक्नुवन्ति न। किमस्ति इतः वयं द्वितीयमध्ये पश्यामः न द्वितीयं यत् PDF आसीत् तस्मिन् तत्र दृश्यते सम्यक् प्रकारेण। हरि ओम् दृश्यते वा न। आं महोदय यत् पठितवन्तः तदेव अस्ति। तर्हि अहं यत् दर्शयामि तदेव तद्दृष्ट्वा एकं वाक्यं वदन्तु न। गच्छति गतवान् रामः गतवान् रामः गृहं गतवान् एवं प्रकारेण एकमेकं वाक्यं वदन्तु न। तर्हि अमित जी वदतु आरम्भं करोतु। महोदय वाक्यं वाक्यं वदामि वा आम् अथ किं गच्छति गतवान् गच्छति गतवान् एतद् वाक्यमस्ति। आं महोदय अहं मुम्बै नगरं गतवान् आम् सम्यक् अग्रे वा महोदय न अन्येभ्यः अवसरः भवेत् भवान् एव दिशति वा। अहं चिन्तयामि यत् अग्रे अपि वदामि अस्तु किम् अत्र महोदया नास्मि महोदय महोदया भवति इति स्त्रीलिङ्गे भवान् तु मम लिङ्गपरिवर्तनं करोति। न महोदयः
पुनः महोदय वदति महोदय महोदये इति भवति संबोधने स्त्रीलिङ्गे न तर्हि यदि कस्यापि अहम् उच्चारणं करोमि तदा महोदये वा पुल्लिङ्गे महोदय। महोदय। सीमा महोदय। अहं मन्दिरात् आगतवती। प्रशान्त महोदय। मम गृहे अतिथि आगतवान्। अतिथिः आगतवान्। पूजा जी। अहं पाठं पठितवती। क्रमशः वदन्तु सर्वेपि। ज्योति जी। अहं लेखं लिखितवती। ईशा जी तो बहिः एव अस्ति। प्रवीण महोदय। सर्वज्ञा महोदय। प्रिया विश्वविद्यालये आगतवती। विश्वविद्यालयं न? आगतवती। सम्यक्। नाम सर्वत्र अधुना समस्या भवति अन्तर्जालस्य। यथा अहं श्रुतवान् काश्यामपि समस्या अस्ति। किञ्चित् कालपूर्वम् एका महोदया सन्देशं प्रेषितवती। हरियाणायामपि अस्ति महोदय। अन्य सर्वत्र एवं भवति। हरियाणा राज्ये तो सर्वकार प्रतिबन्धित कृतवती। तर्हि एवं करिष्यन्ति चेत् भविष्यति एव। किसान आंदोलन चलन् अस्ति तस्मात् कारणात् महोदय। अस्तु तर्हि पूजा सियोल जी। महोदय वाक्यमेकं। भवान् रसगोलकं खादितवान्। न रसगोलकं न खादितवान्। क्षमा वदतु। रसगोलकं दृष्टवान् किन्तु न खादितवान्। अस्तु महोदय इदानीं खादतु। इदानीं कुत्र मिलति? प्रकोष्ठे मिलिष्यति वा? नीलाक्षी जी। अहं जलं पीतवती। अस्तु मन्ये सर्वेपि ज्ञातवन्तः। अग्रे चलामि न महोदय। महोदय। महोदयः न महोदय न महोदय। महोदय इदानीं मम भार्या रसगोलकं दत्तवती। अहम् इदानीमेव रसगोलकं खादितवान्। खादितवान् न? अस्तु सम्यक्। गच्छति गमिष्यति। अमितः रसगोलकं खादिष्यति। शिक्षाजी आपणं गमिष्यति। पूजा सियोल विश्वविद्यालयं गमिष्यति अथवा लेखं लेखिष्यति। एवमेव एकम् एकं वाक्यं भवन्तः वदन्तु। शीघ्रं शीघ्रं। सर्वज्ञा जी। अहं शाकलेहं खादितवती। खादितवती तु अभवत्। अग्रे किं करिष्यति? भविष्यत्काले इन फ्यूचर। खादितवती तु यद् आसीत् पास्ट अभवत् न? अहं बेङ्गलूरुनगरं गमिष्यामि। अस्तु नीलाक्षी जी। अहं तत्पट्टिकां खादिष्यामि। किं? तत्पट्टिकां। करपट्टिकाम्। अस्तु खादितवान् खादिष्यामि अपि न? यतोहि समयः भवति कक्षायाः अन्ते एव। अपराजिता महोदय। अहं क्रीडाङ्गणे क्रीडिष्यामि। अस्तु भवती धाविका अस्ति। क्रीडिका। प्रवीण त्रिवेदी प्रशांत महोदय। अन्तर्जालेन माध्यमेन पठिष्यामि। अन्तर्जालेन माध्यमेन पठिष्यामि। अस्तु मदन
मदन जी। अमित शर्मा जी, कुत्र खटर पटर भवति। गोपालकृष्ण मिश्र महोदयः नूतनं वाक्यं वदिष्यति। अस्तु, किमहं वाक्यं वदिष्यामि। अस्तु अस्ति महोदय। अस्तु, अहं नूतनं वाक्यं वदिष्यामि। श्वः अहं विश्वविद्यालयं गमिष्यामि। चलतु, मन्ये ज्ञातवन्तः सर्वेपि एतत् सर्वमपि पठितवन्तः न, केवलं स्मरणार्थम् अत्र भवति। भवन्तः श्रीजवाहरलाल, अस्तु अग्रे, भवन्तः श्रीजवाहरलालनेहरूं जानन्ति किम्? उत्तरं वदन्तु। आम् जानीमः। आसीत्, सः भारतस्य प्रथम प्रधानमन्त्री आसीत्। भारतस्य प्रधानमन्त्री श्रीमान नरेंद्र मोदी अस्ति, अथवा नरेंद्र दामोदर दास मोदी अस्ति। भारतस्य प्रथमः प्रधानमन्त्री श्री जवाहरलाल नेहरू आसीत्। लाहौर नगरं कुत्र अस्ति? लाहौर नगरं पाकिस्ताने अस्ति। स्वातन्त्र्यात् पूर्वं लाहौर नगरं कुत्र आसीत्? लाहौर नगरं भारते आसीत्। लाहौर नगरं भारते आसीत्, अथवा पंजाब नगरं भारते आसीत्, तत्रापि एक पंजाब अस्ति न। महोदय, अत्र स्वतन्त्रतातः पूर्वं न भवितुं शक्नोति वा? किम्? स्वतन्त्रतातः पूर्वं किमर्थं न भवितुं शक्नोति? भवान् इच्छति चेत् सर्वमपि भविष्यति। भवान् इच्छति तर्हि भवेत् न, कथं न भविष्यति? गतमासे विद्यालयः न आसीत्। वाक्यं शुद्धं तु न भविष्यति। न शुद्धं चकाचक अस्ति वाक्यं भवतः। अत्र पश्यन्तु अग्रे, गतमासे विद्यालयः न आसीत्, आगामि मासे, अत्र आगामि अस्ति, यदि सन्धि भविष्यति चेत् ह्रस्व इकारः आगामि भविष्यति। आगामि मासे विद्यालये परीक्षा भविष्यति। गत आगामि, गतदिने विद्यालयः उद्घटितः न आसीत्, न, गतदिने विद्यालयः उद्घटितः आसीत्, आगामि दिने विद्यालयः उद्घटितः न भविष्यति, अथवा विद्यालये अवकाशः भविष्यति। गतमासे एवमेव गतदिवसे, गतदिवसे आगामी दिवसे, गतसप्ताहे आगामि सप्ताहे, गतमासे आगामि मासे, गतवर्षे आगामि वर्षे। एवमेव एकं वाक्यं वक्तुं शक्नुवन्ति। यथा गतवर्षे अहं गतवर्षे जनवरी मासस्य गतवर्षे अहं नागपुरं गतवान् आसम्, आगामि मासे जम्मू कश्मीरं गमिष्यामि। गतवर्षे एवमेव गतमासे, गतमासे अथवा विगतमासे अहम् उत्तरप्रदेशे आसम्, आगामि मासे मध्यप्रदेशं गमिष्यामि। एवमेव वाक्यानि वक्तुं शक्नुवन्ति भवन्तः। अत्रैव अस्ति केवलं। तर्हि वदन्तु अमित जी। आं महोदय। गतमासे अहं देहली
नगरे आसम् आगामी मासे अहम हिमाचल नगरे भविष्यामि। सम्यक् सम्यक् अस्ति वा? आम् अर्थं न सम्यक् अस्ति। भवान् तूष्णीम् अभवत्। अहं न चिन्तयामि यत् तूष्णीं सम्यक् नास्ति। किम् अस्ति यत् मम मन अद्य द्वितीयस्थाने अपि किञ्चित् मध्ये मध्ये भवति न, तस्मात् अद्य नाम अद्य व्याकरणस्य कक्षा अपि अस्ति न, तर्हि तस्य PDF इत्यादिकं डौन्लोड् कृत्वा, नाम आदिनं तु अहं विश्वविद्यालये आसम्, अवकाशः आसीत्, तथापि महोदय। प्राध्यापकेन सह सायङ्काले आगतवान् सार्धपञ्चवादने, किं षड्वादनम् अभवत्, नाम पूजादिकं कृत्वा अनन्तरं पुनः साक्षात् तत्र पाठनं, महोदयेन सह वार्ता जाता। महोदय उक्तवान् यत् अहं तु चिन्तितवान् सोमवासरात्, किन्तु महोदयः एव उक्तवान् आसीत् यत् मङ्गलवासरे अथवा शनिवासरे यस्य कार्यस्य आरम्भः भवति तत् कार्यं सफलतां प्राप्नोति। तर्हि तस्य महोदयस्य निर्देश कथनानुसारम् अद्य आरम्भः भविष्यति, अनन्तरं सोमवासरे बुधवासरे शुक्रवासरे च कक्षा चलिष्यति, दिवसे दिन। तर्हि अग्रे पश्यन्तु। गतदिवसे आगामी दिवसे गतमासे आगामी मासे मन्ये ज्ञातवन्तः न सीमाजी? महोदय, गतदिने अहम् आपणं गतवती, आगामी दिने अहं मन्दिरं गमिष्यामि। अपराजिताजी? गतवर्षे अहं गृहं गतवती, आगामि मासे अहं गृहं गमिष्यामि। पूजा सियोल जी? गतमासे अहं मातामही गृहे आसम्, मातामह्याः आगामि मासे अहं विश्वविद्यालये भविष्यामि। अस्तु। प्रशांत अड्बणे महोदय? गतसप्ताहे अहं व्याकरणं पठामि, आगामि मासे अहं श्लोकं पठिष्यामि। तर्हि पठामि स्थाने गतमासे पठितवती, आगामि मासे पठिष्यामि न, तत्र तारतम्यता अपि भवेत्। सर्वज्ञा महोदय? गतमासे अहं गृहं गतवती, आगामि मासे अहं लखनौ गमिष्यामि। अब इदानीं भवन्तः दृष्ट्वा अत्र वदन्तु किम् आवश्यकं किं न आवश्यकं न, भवद्भ्यः किं किम् आवश्यकम् अस्ति किं न आवश्यकम् अस्ति न, ज्ञातवन्तः? यथा पश्यन्तु, जलम् आवश्यकम् अथवा मास्तु? आवश्यकं। जलम् आवश्यकं न, ज्ञानम् आवश्यकं। सुखं ज्ञानम् आवश्यकम्। आवश्यकं। सुखं मास्तु? अस्तु, अहं नाम स्वीकरोमि। सीमा गौतम जी, भवती एव आरम्भं करोतु न। उत्कोचः? अत्र एवं पश्यन्तु, अत्र किमस्ति, लिङ्गानुसारं भवति। अत्र तु केवलं यत्र न भवति बोधः तत्र सर्वत्र प्रायशः नपुंसकलिङ्गे एव। जलं ज्ञानं सुखं धनं तु नपुंसकलिङ्गे, अतः आवश्यकमेव, किन्तु उत्कोचः पुल्लिङ्गे, अतः अत्र भविष्यति आवश्यकः। उत्कोचः आवश्यकः, न आवश्यकः चेत् मास्तु, उत्कोचः मास्तु, यशः आवश्यकः न। यदि स्त्रीलिङ्गे अस्ति चेत् चिन्ता, यदि आवश्यकी अस्ति कस्यापि कृते चेत् आवश्यकी अथवा चिन्ता मास्तु। एवं प्रकारेण अत्र भवितुं शक्नोति लिङ्गानुसारं वाक्यं। तर्हि उत्कोचः, शिक्षानायक जी आगतवती अथवा बहिः एव अस्ति? श्री महोदय, अहं यूट्यूब माध्यमेन पुनः द्रक्ष्यामि।
अस्तु, चिन्ता मास्तु। अस्तु, नीलाक्षी महोदय भवती वदतु। उत्कोचः। उत्कोचः मास्तु। किं भवति उत्कोचः? सत्यं। गुरुजी उत्कोचस्य अर्थः किम्? हाँ, नीलाक्षी जी उक्तवती यदि ज्ञानं नास्ति, नीलाक्षी जी उक्तवती इदानीमेव। अन्ये श्रुतवन्तः? आम् महोदय। किम्? कोचः रिश्वत्। रिश्वत्, घूस। आम् महोदय। आङ्ग्ले किं भवति? करप्शन। रिश्वत् इष्यत् वक्तुं शक्नुवन्ति। आङ्ग्ले भवति ब्राइब। ब्राइब एव भवति। अस्तु, तर्हि ज्योति महोदय किम् आवश्यकं किं मास्तु? यशः यशः आवश्यकः। सम्यक्। अपराजिता जी अग्रे। गृहम् आवश्यकम्। पूजा जी। प्रशांत महोदय वदतु। कष्टम् आवश्यकम्। कष्टं किमर्थम् आवश्यकं? कष्टं मास्तु। कष्टं दुःखं किमर्थम् इच्छति? मैं पढ़ाई में मेहनत वो बोल रही थी। अच्छा, एवं मास्तु। नाम कष्टं तु एका एव उक्तवती आसीत्, नाम कुन्ती। यदा भगवान् श्रीकृष्णः गच्छन् आसीत् द्वारिकां, तदा पृष्टवान् यत् यतोहि तस्य कृष्णस्य भुवा आसीत् न, पितृस्वसा। तर्हि भवती म्यूट् करोतु, अनावश्यकं ध्वनिः न आगच्छेत्। तर्हि उक्तवती यत् भगवान् श्रीकृष्णः उक्तवान् न, पितृस्वसे भवती किम् इच्छति वदतु। तर्हि सा उक्तवती यत् मह्यं दुःखं ददातु। भगवान् श्रीकृष्णः पृष्टवान् किमर्थं? दुःखं किमर्थं? भवती तु आरम्भे एव दुःखं प्राप्तवती न। यः पतिः आसीत् सः पाण्डुरोगेण पीडितः, तस्य मृत्युः अभवत्। तदनन्तरं यः प्रथमः पुत्रः तं त्यक्तवती लोकलज्जाभयकारणात्, ततः पूर्वं यदासीत्, अनन्तरमेव दुःखं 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 प्राप्नुवन् अस्ति न। एतावत् दीर्घं सुदीर्घं यत्र युद्धम् अभवत्, अनन्तरम् अपि वदति भवती यत् दुःखं मह्यं ददातु। तदा सा उक्तवती यदा दुःखं भवति, कष्टं भवति, तदा भवान् मम पार्श्वे भवति। सुखं भविष्यति चेत् अहमपि सम्भवतः विस्मर्तुं शक्नोमि, स्मरणं कर्तुं शक्नोमि। किन्तु यदि दुःखं भविष्यति, कष्टं भविष्यति, तदा तु अहं स्मरामि अपि, तथा च भवान् अपि मम पार्श्वे एव भविष्यति। कष्टं तु महान्तः जनाः एव इच्छन्ति, तो तस्मिन् भवती अपि अस्ति। अस्तु, सम्यक्। तत्तु उक्तमपि अस्ति, सुखार्थी त्यजेत् विद्याम्। यः सुखम् इच्छति, अतः कष्टं तु आवश्यकमेव। सम्यक्। पूजा सियोल जी, किम् आवश्यकं किं मास्तु? शीघ्रं वदतु, भवत्याः वचनान् परमहम् अग्रे चलामि। धैर्यम् आवश्यकं, भयं न आवश्यकम्। भयं मास्तु। अत्र यदि सरलं वाक्यमस्ति मास्तु, तर्हि किमर्थं नावश्यकम् इति वदति? अभवत् अथवा न अभवत्। रात्रिभोजनम् अभवत् अथवा न अभवत्? न अभवत्। रात्रिभोजनं न अभवत्।
रात्रिभोजनं न अभवत्। पूजा अभवत् पूजा अभवत्। पूजा अभवत् आम् प्रातः अल्पाहारः अभवत् अभवत्। अग्रे स्नानम् अभवत्। अभवत् अथवा न अभवत् अभवत्। अभवत् कोऽपि एवमपि अस्ति यस्य न अभवत् न महोदय अस्तु सूर्यास्तः सूर्यास्तः अभवत् मध्यरात्रिः मध्यरात्रि मध्यरात्रिः न अभवत् अद्य वृष्टिः न अभवत् अग्रे वदन्तु क्रमशः किम् अभवत् किं न अभवत् परीक्षा न परीक्षा न अभवत् अस्तु दशवादनं न अभवत् सम्यक् अग्रे युद्धम् अभवत्। अभवत् परमाणु परीक्षणम् अभवत् अभवत्। प्रातः कालम् अभवत् अभवत्। भारत चीन युद्धम् अभवत् महाभारतम् अभवत् अभवत्। रामायणम् अभवत् अभवत्। रक्षाबन्धनं न अभवत् अस्तु अग्रे चलामः किमर्थं ददाति अस्तु आसीत् इत्यस्य अभ्यासः न जातः आसीत् न अग्रे चलामः गुरुवासरे अस्माकं कक्षा आसीत् किम् आसीत्। आसीत् आसीत्। अत्र वाक्यानुसारं वदन्तु न आसीत् न अथवा अत्र रविवासरं चिन्तयतु न रविवासरे अस्माकं कक्षा आसीत् किम् न आसीत्। न आसीत् तर्हि रविवासरे किम् आसीत् रविवासरे अवकाशः आसीत् अवकाशः आसीत् रविवासरे अवकाशः आसीत् आषाढी एकादशी कदा आसीत् उत्तरप्रदेशदिनं कदा आसीत् महाराष्ट्रदिनं कदा आसीत् अभवत् न पूर्वं महाराष्ट्रदिनम् आसीत् मध्ये आगतम् आसीत् मे मासस्य प्रथमदिनाङ्के महाराष्ट्रदिनम् आसीत् अग्रे अपि आगमिष्यति मानसरोवरं कुत्र अस्ति मानसरोवरं भारतदेशे अस्ति। आसीत् इति लिखन्ति ह्यः गुरुवासरः आसीत् ह्यः तु शुक्रवासरः आसीत् ह्यः शुक्रवासरः आसीत् एवमेव ह्यः षोडशदिनाङ्कः आसीत् एवमेव नाम वक्तुं शक्नुवन्ति न पुनः मन्ये अहं यदि औषधं स्वीकरिष्यति तर्हि स्वस्थः भविष्यति यदि प्रवासं करिष्यति तर्हि अनुभवं प्राप्स्यति यदि तर्हि एकम् एकं वाक्यं वदन्तु यदि संस्कृतं पठिष्यति तर्हि आनन्दं भविष्यति। तर्हि आनन्दः भविष्यति आनन्दः आनन्दम् अस्ति अस्तु आनन्दमेव अग्रे यदि योगासनं करिष्यति तर्हि स्वस्थं भविष्यति स्वस्थः स्वस्थः अथवा स्वस्य कृते तर्हि स्वस्था भविष्यामि न एवमपि वक्तुं शक्नोति अपराजिता महोदय यदि आपणं गच्छामि तर्हि फलं क्रेष्यामि।
यदि आपणं गच्छामि तर्हि फलं क्रेष्यामि। सम्यक्। ज्योति जी, यदि ज्वरः अस्ति तर्हि औषधं स्वीकरिष्यति। औषधं स्वीकरिष्यामि अथवा स्वीकरिष्यति, तदपि सम्यक्। सम्यक्। ओम प्रवीण त्रिवेदी महोदय। प्रवीण महोदय। यदि शैत्यम् अस्ति तर्हि स्वेदकं धारिष्यामि। आम्, सम्यक्। सर्वज्ञा महोदय। यदि विद्यालयं गच्छामि तर्हि अध्ययनं करिष्यामि। सम्यक्, उत्तमम्। यदि तर्हि। अन्ये पुनः यावत् अहं नाम न स्वीकरोमि तावत् वदन्ति एव न। यदि तर्हि अत्र वाक्यं दृष्ट्वा वक्तुं शक्नुवन्ति। प्रिया भारती जी। प्रिया भारती जी, अस्तु। मदन काप्रे महोदय। यदि विराम अस्ति तर्हि आगच्छ। यदि विरामः अस्ति तर्हि आगच्छ। सम्यक्, शोभनम्। पुनीत कुमार जी। यदि भवान् गच्छति तर्हि अहमपि आगच्छामि। आगच्छतु आगच्छतु, चलामः, मिलित्वा चलावः वयं। सीमा गौतम जी। यदि भोजनं रुचिकरम् अस्ति तर्हि जनाः खादन्ति। अस्तु, भवती न खादिष्यति वा? जनाः एव खादन्ति। अग्रे पश्यामः। अध्यापकः सुधाखण्डेन लिखति। सुधाखण्डः सुधाखण्डेन। दण्डः दण्डेन। वृद्धा दण्डेन चलति। अत्र एकोऽपि एवं न वदेत् यत् दण्डेन, एवं न, दण्डेन। हस्तः हस्तेन। बालिका हस्तेन दर्शयति। तर्हि नखः नखेन। स्यूतः दण्डः मार्गः मार्गेण। चषकः चषकेन। चमसः तालः तालेन। हस्तः खड्गः खड्गेन। दन्तकूर्चः क्रौञ्चः। अस्तु, एवमेव अग्रे भवन्तः वाक्यानि वक्तुं शक्नुवन्ति। यथा जनाः विमानं विमानेन। जनाः विमानेन प्रयाणं कुर्वन्ति। सः उपनेत्रम् उपनेत्रेण। सः उपनेत्रेण पश्यति। कृषकः हलेन कर्षति। तर्हि हलम् एतस्य नाम अभ्यासम् अहं श्वः कारयिष्यामि। केवलम् अत्र परिवर्तनं कुर्वन्तु न। पुस्तकं पुस्तकेन। उपनेत्रं उपनेत्रेण। विमानं विमानेन। पात्रं पात्रेण। औषधं औषधेन। मुखं मुखेन। रक्तं रक्तेन। करवस्त्रं। आम्, सम्यक्। तर्हि इदानीम् अत्रैव वयं विरमामः। श्वः इतः अग्रे चलिष्यामः न। शान्तिमन्त्रम् उक्त्वा वयं विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः।
ये व्याकरणकक्षां कर्तुम् इच्छन्ति ते अत्र भवितुं शक्नुवन्ति, ये न इच्छन्ति ते गन्तुमर्हन्ति।